येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं मुनित्रयं नमस्कृत्य तदुक्तैः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। इदानीं तत्र परिमाण विस्त आचित कंपल्येभ्यो न तद्धितलुकि इति सूत्रं प्रचलति। तत्र परिमाण विस्ताचित कंपल्येभ्यो न तद्धितलुकि तत्र सूत्रार्थः स्पष्टीकृतः। अपरिमाणान्तात् विस्ताद्यन्तात् च दिकोः नीप् न स्यात् तद्धितलुकि सति इति अस्माभिः पंचभिः अश्वैः क्रीता पंचाश्व इति ये 1 2 3 4 5 6 इति कस्य अस्ति कृपया म्यूट। अस्तु तत्र तदुदाहरणम् अपरिमाण इति विषये यत् उदाहरणमस्ति तदस्माभिः दृष्टं। तदनन्तरं पुनः अग्रे एतत् सर्वं चर्चितमस्माभिः। पंचभिः अश्वैः क्रीता इति पंचाश्वा तत्र आर्ह्यष्ठक् अध्यर्थ इति तत्र किं भवति लुक्लोपः भवति तद्धित प्रत्ययस्य लुक्लोपः भवति इति उक्तं। तर्हि तावत्पर्यन्तम् अस्माभिः ह्यः चर्चितमस्ति। इदानीम् अग्रे गच्छामः। तर्हि अपरिमाण इत्यस्य उदाहरणम् उक्त्वा इदानीं द्विगुसमासः कीदृशः विस्तान्त विस्त इति शब्दः यस्य अन्ते भवति तादृश एकम् उदाहरणं दर्शयति। तत्र किम् उदाहरणं दर्शयति तत्र कः शब्दः द्विविस्त इति शब्दः। द्वौ विस्तौ पचति इत्यर्थे तत्र विस्तौ इति विस्त इति शब्दः परिमाणवाचकः शब्दः। तत्र यदा किं वदामः किं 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 यदा तस्य कृते तत्र विवरणं दत्तमस्ति। मनोरमायां कदाचित् स्यात् एकः परिमाणवाचकः शब्दः सः, परन्तु अत्र अस्ति गुञ्जा पञ्चतु माष स्यात् ते सुवर्णस्तु षोडश इति अस्ति। तत्र एते सर्वे परिमाणवाचकाः शब्दाः तत्र सन्ति। तत्र अस्ति खलु भवतः मनोरमायाम् अस्ति, मनोरमायां दृश्यते एकक्षणम्। अस्तु कुत्रचित् अस्ति मनोरमायाम्, अहं दृष्टवान् इति मन्ये। अस्तु
अत्र अस्ति पश्यतु गुञ्जा पञ्चतु माषस्यात् ते सुवर्णस्तु षोडश फलं सुवर्णश्चत्वार पञ्चवापि प्रकीर्तितं फलद्वयं तु प्रसृतं द्विगुणं कुडबं मतं चतुर्भि कुडबै प्रस्थश्चत्वार आठकः इति तत्र एते सर्वे परिमाणवाचकाः शब्दाः तत्र सन्ति तत्र एवं तदेव तत्र अयमपि परिमाणवाचकः शब्दः द्विविस्ता इति शब्दः तत्र एते सर्वे परिमाणान्तत्वात् इति तत्र दत्तं तर्हि परिमाणवाचकशब्दानां तत्र उदाहरणं दत्तमस्ति द्वौ आठकौ पचति इति तत्र आठकशब्दः तत्र आगतः अयमपि शब्दः एवं परिमाणवाचकः शब्दः तत्र तत्र एवमस्ति द्वौ बिस्तौ इति द्वौ बिस्तौ पचति इति अर्थे तत्र द्वौ बिस्ता इत्युक्ते 80 गुञ्जा एक द्वौ बिस्तौ इति अर्थात् 40 गुञ्जा एक बिस्ता तर्हि एवं तत्र एवं पुरातनकालस्य परिमाणवाचकशब्दाः एते सर्वे तादृश सुवर्णम् इत्यादिकं यत्र यत्र सुवर्णादिकं तत्र किं करोति द्रवीकरोति यदा उष्णीकृत्य तद् अस्ति खलु तस्यैव नाम बिस्ता इति उच्यते द्विबिस्ता इति तर्हि तत्र तादृशं सुवर्ण एतावत् सुवर्णं यदा तत्र द्रवीकर्तुं शक्नोति तत्र उष्णीकृत्य तर्हि तादृशं कार्यं करोति सा महिला वा भवतु अथवा तत्र किं वदामः तादृशस्थानं वा भवतु किमपि भवितुमर्हति परन्तु अत्र स्त्रीलिङ्गप्रत्ययः अस्ति खलु तेन काचित् यत् तर्हि द्वौ बिस्तौ पचति इत्यर्थे तत्र तद्धितार्थो उत्तरपदसमाहारे च इति सूत्रेण तत्र समासः भवति तत्र कः समासः भवति द्विगुसमासः भवति द्विगुसमासानन्तरं तत्र ठक् प्रत्ययः भवति तत्र सम्भवत्यवहरति इति तत्र सूत्रमस्ति तेन अत्र दत्तं स्यात् कदाचित् न एकक्षणं नास्ति अस्तु तत्र ठक् प्रत्ययः भवति एकक्षणम् अहं दर्शयामि तत्र एकं सूत्रमस्ति तस्य कृते एकक्षणम् एतदस्ति सूत्रं सम्भवत्यवहरति पचति इति सूत्रमस्ति सम्भवति अवहरति पचति इति तत्र एतदस्ति तत्र ठञ् प्रत्ययः विधीयते अनेन सूत्रेण तत् सम्भवति अवहरति पचति समर्थानां प्रथमात् परः ठञ् प्रत्ययः तत्र एवं सूत्रार्थः भवति प्रत्ययः ढञ् प्रत्ययः वा सम्भवति पचति इति तस्मात् एवं पचति एतेषु त्रिषु यथा विहितं प्रत्ययः भवति इति अधिकारः तत्र ढञ् प्रत्ययः वा ठक् प्रत्ययः तस्य अध्यर्थपूर्वात् इति लुक् भवति तद्धितप्रत्ययस्य अत्र लुक् लोपः भवति तर्हि द्विबिस्ता इति भवति तत्र किमस्ति द्वौ बिस्तौ पचति इत्यर्थे द्विबिस्तशब्दात् तत्र तस्मिन् अर्थे ठक् प्रत्ययः समासः ठक् प्रत्ययः तदनन्तरं पुनः तस्य लुक् लोपः तस्य द्विगुसमासस्य दिगोः इति सूत्रेण तत्र ङीप् प्रत्ययः भवितुमर्हति तत्र अत्र एतत् द्विबिस्त इति शब्दः किं भवति द्विबिस्त इति शब्दः तस्मात् ठक् प्रत्ययः ठञ् प्रत्ययः ठक् वा ठञ् वा भवतु तत्र यथा योग्यं प्रत्ययः भवति इति अस्ति अत्र
ठक् प्रत्ययः निर्दिष्टः दृश्यते, ठक् प्रत्ययः भवति। तर्हि तत्र तस्य लुक् लोपः भवति, ठक् प्रत्ययस्य पूर्णरूपेण लोपः भवति, लुक् लोपः भवति। तर्हि तत्र यः अपि एवमेव अस्माभिः चर्चितं तद्धिद लुक् आवश्यकं, तद्धिद लुक् भवति चेदेव ङीप् निषेधः भवति। तद् अस्य सूत्रस्य एवम् अस्ति खलु, तद्धिद लुकि इति अस्ति। तर्हि तद्धिद प्रत्ययस्य लुक् लोपः भवति। वस्तुतः तत्र किं भवितुम् अर्हति, तत्र ङीप् प्रत्ययः द्विकोः इति तत्र ङीप् भवितुम् अर्हति। तस्य निषेधेन तत्र किं भवति, अत्र निषेधः क्रियते अनेन सूत्रेण। बिस्तान्तशब्दः द्विगुसमासः तद्धिद लुक् अस्ति, तेन कारणेन तस्मात् पुनः तस्मात् अजाद्यदष्टाप् इति टाप् प्रत्ययः भवति। तत्र सवर्णदीर्घे द्विबिस्ता इति प्रातिपदिकं भवति। तस्मात् सुप्रत्यये तस्य लोपे हल्ङ्याभ्यो लोपे तत्र द्विबिस्ता इति रूपं तत्र भवति। द्विबिस्ता इति तत्र शब्दरूपमस्ति इति एकम् उदाहरणं। तत्र पुनः द्वितीयः शब्दः अस्ति, तत्र आचित इति शब्दः। आचित इति शब्दस्य उदाहरणमस्ति, तत्र किं दत्तमस्ति, तस्य कृते उदाहरणमस्ति द्व्याचिता इति उदाहरणमस्ति। द्व्याचिता इति तत्र पश्यतु, द्व्याचिता इति उदाहरणं। तत्र तस्य कृते द्वौ आचितौ वहति, द्वौ आचितौ वहति इत्यर्थे द्व्याचिता इति शब्दः। तत्र अयं शब्दः अपि एवमेवं परिमाण अर्थः अस्ति। तत्र किम् अस्ति, तत्र यदा यानस्य इत्यादिकं तत्र यानस्य किमपि एतत् करोति इत्यर्थे तत्र एतस्य शब्दस्य अर्थः द्वौ आचितौ वहति इति तद्धिदार्थ उत्तरपदसमाहारे च इति तत्र वार्तिकेन सूत्रेण तत्र समासः भवति। आठकाचितपात्रात् को अन्यतरस्याम्, अनन्तरं दिकोष्टंश इति वैकल्पिक खप् प्रत्ययः वा ठन् प्रत्ययः अपि भवति। एतत् सर्वं तत्र भवितुम् अर्हति। एतत् तद्धिदप्रकरणे वयं पठितवन्तः। तदनन्तरं पुनः तत्र वैकल्पिक खप् प्रत्ययः अपि भवितुम् अर्हति, ठन् प्रत्ययः अपि भवितुम् अर्हति। अर्हाद् अगोपुच्छ परिमाणात् ठक् इति सूत्रेण पुनः ठक् प्रत्ययः अपि तत्र भवति। तत्र एवं भिन्न भिन्न भवति। अन्ततो गत्वा तत्र शब्दः अस्ति द्व्याचित इति शब्दः। द्व्याचित इति शब्दः, द्व्याचित इति शब्दात् अर्हाद् इति सूत्रेण ठक् प्रत्ययः निर्दिष्टः मनोरमायां। पश्यामि, मनोरमायाम् अस्ति वा इति पश्यामि। न, तत्र शब्दस्य तत् नास्ति। अर्हाद् अगोपुच्छ परिमाणात् ठक् इति ठक् प्रत्ययान्तः शब्दः एषः। द्व्याचित शब्दः ठक् प्रत्ययान्तः। तत्र पुनः अध्यर्थसूत्रेण तस्य लुक् लोपः भवति। सूत्रद्वयं स्मर्तव्यं। द्वौ आचितौ, द्वौ आचितौ वहति इत्यर्थे, द्वौ आचितौ वहति इत्यर्थे ठक् प्रत्ययः, ठक् प्रत्ययस्य लुक् लोपः। तर्हि किं भवति, द्वि आचितौ, द्व्याचित शब्दः भवति। एवं शब्दः भवति, द्व्याचित इति शब्दः भवति। द्वौ आचितौ वहति इति द्व्याचित शब्दात् तत्र किं ठक् प्रत्ययः भवति, तस्य लोपः भवति। तदनन्तरं तत्र दिकोश्च इति सूत्र, दिकोः इति सूत्रेण तत्र ङीप् भवितुम् अर्हति दिगुसमासः इति कृत्वा, परन्तु तस्य अनेन सूत्रेण निषेधे किं भवति, अजाद्यदष्टाप् इति टाप् प्रत्ययः द्व्याचिता
इति रूपं भवति। द्व्याचिता इति टाप् प्रत्ययान्तः शब्दः। द्व्याचिता इति भवति। तस्मात् सुप्रत्ययस्य हल्यादिलोपे द्व्याचिता इति तत्र अयं शब्दः। इतोपि एकम् उदाहरणमस्ति। तत्र कम्बल्यशब्दस्य उदाहरणमस्ति। अग्रिमम् उदाहरणं तत्र द्विकम्बल्या इति शब्दः अस्ति। द्विकम्बल्या इति शब्दः तत्र दत्तः अस्ति। तत्रापि एवमेवं रूपं भवति। यदा तत्र यदा कम्बलद्वयं दत्वा यत् स्वीकृतं क्रीतं कम्बल्या क्रीतम् इत्यर्थे क्रीतार्थे अस्ति तत्र यदा यदा तत्र तादृश अर्थे अस्ति तस्मिन् अर्थे एवमेवं तत्र उदाहरणमस्ति। तावदेव द्विकम्बल्या इति समानमस्ति रूपं समानमेव तत्र पश्यतु। द्विकम्बल्या इति द्विकम्बल्या इत्यर्थे कम्बलस्य विकारः इति तत्र काम्बल्य इति शब्दः कम्बल्यम् इति शब्दः अस्ति। द्वाभ्यां कम्बल्याभ्यां क्रीता इति विग्रहवाक्यं भवति। द्वाभ्यां कम्बल्याभ्यां क्रीता। कम्बलस्य विकारः इत्यर्थे कम्बल्यशब्दः कम्बल्यशब्दः तदर्थं विकृते प्रकृतौ इति कम्बलशब्दात् वार्तिकेन यत् प्रत्ययान्तः शब्दः अस्ति। कम्बल्य इति यत् प्रत्ययान्तः शब्दः कम्बल्य कम्बलस्य विकारः तर्हि कम्बल्यम् द्वाभ्यां कम्बल्याभ्यां क्रीता इत्यर्थे द्विगुसमासः तद्धितार्थ उत्तरपद समाहारे च इति सूत्रेण तत्र समासः। तेन क्रीतम् इत्यर्थे ठञ् प्रत्ययः। द्विकम्बल्य शब्दात् ठञ् प्रत्ययः। द्विकम्बल्य शब्दात् ठञ् प्रत्ययः भवति। ठञ् प्रत्ययस्य यथा पूर्वं लुक् लोपः भवति। यथा पूर्वं लुक् लोपः भवति। तर्हि कथम् अवशिष्यते? द्विकम्बल्य इति प्रातिपदिकं भवति। द्विकम्बल्य इति प्रातिपदिकं भवति। तत्र द्विकम्बल्य इति प्रातिपदिकं भवति चेत् तत्र द्विकम्बल्य इति प्रातिपदिकात् नीप् प्रत्ययः भवितुम् अर्हति। अनेन सूत्रेण तस्य निषेधः क्रियते। तर्हि अजाद्यदष्टाप् इति सूत्रेण तत्र टाप् प्रत्ययः भवति। टाप् प्रत्ययः भूत्वा तत्र किं भवति? पुनः सवर्णदीर्घे एवं द्विकम्बल्या इति तत्र प्रातिपदिकं भवति। द्विकम्बल्या इति द्वाभ्यां कम्बल्याभ्यां क्रीता इत्यर्थे तत्र द्विकम्बल्या इति भवति। तस्मात् सुप्रत्यये तस्य लोपे द्विकम्बल्या इति शब्दः भवति। एवं तत्र स्त्रीलिङ्गशब्दः। तत्र पुनः एकं दलप्रयोजनमपि अस्ति तत्र प्रतिपादितमस्ति। द्विकम्बल्या इति अस्ति। परिमाणान्तशब्देभ्यः एव अयं नियमः भवति। अपरिमाणान्तशब्देभ्यः यदि परिमाणवाचकः इति चेत् यत्र परिमाणवाचकः शब्दः भवति तत्र तु एवं न भवति। तत्र यत्र एते सर्वे शब्दाः तद्दत्वा स्वीकृतमस्ति परन्तु तत्र परिमाणार्थत्वं तेषां नास्ति। तथा नास्ति डैरेक्ट्। तत्र परिमाणान्तात् तु द्व्याढकी इति एकम् उदाहरणम् एकं प्रत्युदाहरणं तत्र दत्तमस्ति। द्व्याढकी इति अस्ति। तत्र द्व्याढकी इत्यत्र किं भवति? तद्धितलुकि इति किमर्थं तत्र प्रयोगः कृतः इति अस्ति। अर्थात् क्षम्यतां तदनन्तरमस्ति परिमाणान्त इति अपरिमाणान्त इति। परिमाणान्तशब्दः भवति चेत् तत्र तु ङीप् निषेधः न भवति। तत्र तु ङीप् भवति दिगोः इति सूत्रेण द्वौ
आठकौ पचति, द्वौ आठकौ पचति इत्यर्थे तत्र आठकाचितपात्रात् घो अन्यतरस्यां तत्र द्विगोष्ठं श इति तत्रापि एवमेवं भवति। किं भवति? द्व्याठकौ इति अस्ति खलु, द्व्याठकौ। एकक्षणं न किञ्चित् एकक्षणं। द्वौ कथमस्ति तस्य विग्रहवाक्यं किं भवति? द्वौ आढकौ पचति। द्वौ आठकौ पचति इति अस्ति। तत्रापि एकक्षणं ठञ्प्रत्ययः भवति खलु। अस्तु, आठकशब्दः परिमाणवाचकः। आठकशब्दः परिमाणवाचकः तत्र अस्ति। वयम् इतः पूर्वं यदा अहं तद्धितप्रकरणं पाठितवान् तत्रापि उक्तवान् अस्ति। आठकशब्दः कश्चन किं वदामः एक परिमाणवाचकः शब्दः। तत्र परिमाणान्तत्वम् अस्ति इति कृत्वा तत्र अयं निषेधः न भवति। तस्य व्यावृत्तिनिमित्तं सूत्रे आठकशब्दः परिमाणार्थः शब्दः। तर्हि तत्र परिमाणार्थत्वम् अस्ति इति कृत्वा तत्र अयं ङीप् निषेधः नास्ति, तदनिष्टमस्ति। तेन कारणेन तदर्थं तत्र परिमाणशब्दः प्रयुक्तः। तेन द्व्याढकी इत्यत्र ङीप् निषेधः न भवति, ङीप् भवति द्व्याढकी इति भवति। अपरं तत्र दत्तमस्ति तद्धितलुकि इति। किमर्थं? सूत्रे तद्धित प्रत्ययस्य यत्र लुक् लोपः भवति तत्रैव अयं नियमः भवति, अन्यत्र न भवति। तस्मादेव तद्धितलुकि इत्यस्य कृतेपि तत्र यत्र यत्र तद्धितप्रत्ययस्य लोपः भवति यदा तत्रैव अयं नियमः भवति, अन्यत्र तु न भवति। तद्धितलुक् यत्र न भवति तत्र तु ङीप् प्रत्ययः भवति। यदा समाहारे पञ्चाश्वी इति उदाहरणं, तत्र एवमस्ति। पञ्चानाम् अश्वानां समाहारः, पञ्चानाम् अश्वानां समाहारः इत्यर्थे द्विगुसमासः भवति। तत्र पञ्चाश्वशब्दः भवति, पञ्चाश्वशब्दः भवति। पञ्चानाम् अश्वानां समाहारः इत्यर्थे पञ्चाश्वशब्दः भवति। पञ्चाश्वशब्दः भवति चेत् तत्र ङीप् प्रत्ययः भवति। तत्र किमस्ति? तत्र एतस्य लोपः नास्ति। पञ्च अश्व, तत्र तद्धितलुक् नास्ति। तद्धितलुक् नास्ति इति कृत्वा तत्र ङीप् प्रत्ययः भवति। पञ्चाश्व इति शब्दः भवति। साक्षात् पञ्चानाम् अश्वानां समाहारः इत्यर्थे पञ्चाश्वशब्दः। तत्र तद्धितप्रत्ययः वा लोपः, तद्धितस्य लुक् लोपः वा नास्ति। तेन कारणेन यत्र तद्धितप्रत्ययः भवति तस्य लुक् लोपः भवति, तादृशसन्दर्भे एव ङीप् निषेधः भवति। यत्र तद्धितप्रत्ययः एव नास्ति, लुक् लोपोऽपि नास्ति, तादृशसन्दर्भेषु ङीप् निषेधः न, अर्थात् ङीप् भवति इत्यर्थः। यदा पञ्चानाम् अश्वानां समाहारः इत्यत्र पञ्चाश्वशब्दः द्विगुसमासः, तत्र तद्धितविषयः नास्ति, तद्धितप्रत्ययोऽपि नास्ति, तद्धितलुक् अपि नास्ति। तर्हि तादृशसन्दर्भे ङीप् निषेधः न भवति। तत्र तु साक्षात् किं भवति? तत्र तु ङीप् प्रत्ययः भवति द्विगोः इति। तत्र किं भवति? कथं रूपं भवति? ङीप् प्रत्ययः तत्र पञ्चाश्वी इति रूपं भवति। पञ्चाश्वी इति पञ्चानाम् अश्वानां समाहारः इति तत्र भवति। अस्तु, तावत्पर्यन्तं तस्य विवरणमस्ति। तदनन्तरं वयम् अग्रे गच्छामः। अग्रिमं सूत्रमस्ति काण्डान्तात् क्षेत्रे इति अस्ति। लघु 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 शब्दानाम्, अर्थात् तत्र एकैक अथवा तादृशशब्दानाम् इदानीं विवरणं प्रचलति। विशेषनियमाः सन्ति। काण्डान्तात् क्षेत्रे इति अस्ति तत्र अग्रिमं सूत्रं। तत्र किमस्ति सूत्रं? काण्डान्तात् क्षेत्रे, काण्डान्तात् क्षेत्रे इति द्विपदं सूत्रं। द्विपदं सूत्रं। तत्रापि ङीप् निषेधः अस्ति। ङीप् निषेधः भवति द्विगोः इति सूत्रेण। यः ङीप् प्रत्ययः भवति
तस्य निषेधः क्रियते। ऋण्येभ्यो ङीप् इति ङीप् तिकोः इति अनुवर्तते। पूर्वसूत्रात् तत्र न इति अनुवर्तते। तदनन्तरं पूर्वसूत्रात् तद्धिदलुकि इति अनुवर्तते। अनुपसर्जनात् इति अधिकारः अत्रापि अनुवर्तिरूपेण दत्तमस्ति, परन्तु अधिकारः अस्ति। अनन्तरं तत्र पश्यामः, यदा ङीप् द्विगोः न तद्धिदलुकि इत्यादि सर्वेषामपि अनुवृत्तिः भवति। क्षेत्रे काण्डान्तात्, काण्डान्तात् इति पञ्चमी एकवचनं, क्षेत्रे इति सप्तमी एकवचनं। तर्हि अन्वयः एवं भवति, क्षेत्रे काण्डान्तात् तद्धितलुकि द्विगोः ङीप् न इति अन्वयः भवति। तत्र क्षेत्रे काण्डान्तात् तद्धितलुकि द्विगोः ङीप् न इत्यर्थः। इत्युक्ते काण्डशब्दान्तात् द्विगोः तद्धितलुकि सति क्षेत्रे वाच्ये ङीप् प्रत्ययः न भवति। क्षेत्रे वाच्ये, क्षेत्रे वाच्ये इत्युक्ते कृषिक्षेत्र संबंधी वाच्ये। तत्र क्षेत्र संबंधी कस्मिन्नपि विषये यदि कथयति तत्र वाच्यमस्ति, तादृशार्थे वाच्ये। तत्र तस्मिन् अर्थे क्षेत्रविषये तत्र किमस्ति, तत्र क्षेत्रे क्षेत्रवाचकाः शब्दाः तत्रैव प्रयुज्यन्ते। सामान्यतः क्षेत्रेषु प्रयुज्यन्ते तादृश शब्दाः काण्डशब्दः, काण्डान्तशब्दः, दिगुसमासः। तत्र दिगुसमासः भवेत्, तस्य अन्ते उत्तरपदं तु काण्ड इति भवति, दिगुसमासः भवति, तद्धित लुक् भवति। तर्हि तादृश शब्दात् क्षेत्रे वाच्ये ङीप् प्रत्ययः न भवति। दिगोः इति सूत्रेण, दिगोः इति सूत्रेण यः ङीप् प्रत्ययः विहितः तस्य निषेधः क्रियते। अनेन सूत्रेण तस्य निषेधः क्रियते। तत्रैव तदेव क्षेत्रे यः काण्डान्तः दिगुः ततः न ङीप् तद्धितलुकि सति इति सूत्रार्थः सिद्धान्तकौमुद्यां। क्षेत्रे यः काण्डान्तः द्विगुः ततः न ङीप् निमित्तं तद्धितलुकि सति, तद्धितलुकि सति, तद्धित प्रत्यय से लुक् लोपे सति क्षेत्रे वाच्ये, क्षेत्र विषये वाच्ये एवं नियमः। सूत्रार्थः स्पष्टः अस्ति। तर्हि अत्र किं किं स्यात् निमित्तं, द्विगुसमासः, उत्तरपदं काण्ड इति भवति, उत्तरपदं काण्ड इति भवति, तद्धित लुक् भवति, तद्धित प्रत्ययः भवति, तस्य लुक् लोपः भवति। चतुर्थं निमित्तं क्षेत्रे वाच्ये, अर्थात् क्षेत्र संबंधी कस्मिन्नपि विषये तत्र वाच्ये इति अस्ति। तत्र एवमस्ति, षोडश आरत्न्यायामः दण्डः काण्डः इति उच्यते। भूमि मापनं करोति, तस्य कृते एक यूनिट् अस्ति काण्ड इति। भूमि मापनं कुर्वन्ति खलु, यदा वयं फीट् इत्यादिकम् इदानीन्तनकाले एवं वदामः न, स्क्वयर् फीट्, फीट् इत्यादिकं वदामः, तादृशः कश्चन शब्दः तत्र एवमस्ति। षोडश अरत्नि आयामः दण्डः काण्डः। अरत्न्य इति शब्दः अस्ति, हस्ते यत् परिमितं, हस्तपरिमितम् अरत्न्य इति वदति। एकः हस्ते एवं हस्तं यदि स्थापयति तर्हि तस्य अन्तः भवति, तद् अरत्न्यम् इति उच्यते। तादृश षोडश इति एकदण्डः, तस्य काण्डम् इति उच्यते। तत् पुरातनकाले
भूमिमापनार्थम् अयं शब्दः प्रयुज्यते स्म काण्डे इति। तर्हि तत्र उदाहरणं तत्र अस्ति द्विकाण्डा इति शब्दः। द्विकाण्डा क्षेत्रभक्तिः, क्षेत्रस्य परिमाणं द्विकाण्डा इति उच्यते। द्विकाण्डा क्षेत्रभक्तिः, क्षेत्रस्य विस्तारः। क्षेत्रभक्तिः नाम क्षेत्रस्य विस्तारः। द्वे काण्डे प्रमाणम् अस्याः क्षेत्रभक्तेः इति विग्रहवाक्यम्। किमस्ति? द्वे काण्डे प्रमाणम् अस्याः क्षेत्रभक्तेः इति तत्र विग्रहवाक्यम्। तत्र एवं विग्रहवाक्यम् अस्ति। तत्र अत्र दत्तमस्ति 16 आरत्न्यायामः दण्डः काण्डमिति स्मृतिः। द्वे काण्डे प्रमाणम् अस्याः इति तत्र तद्धितार्थ उत्तरपदसमाहारे च इति तत्र समासः, द्विसमासः। द्विकाण्डशब्दस्य क्षेत्रवर्तित्वे क्षेत्रभक्ति तत्र किमस्ति? नपुंसक द्विकाण्डम् इति, काण्डमिति क्षेत्र नपुंसकशङ्का भवितुमर्हति। काण्डी तद् मा भवतु इति कृत्वा तस्य विशेषणं दत्तं क्षेत्रभक्तिः इति। अत्र तस्य विशेषणमस्ति किं? तत्र क्षेत्रभक्तिः इति विशेष्यं तस्य विशेषणरूपेण द्विकाण्डा इति अस्ति। तर्हि तत्र किमस्ति? द्विगुसमासः तत्र मात्रच् प्रत्ययस्य तत्र प्रमाणे लो द्विगोर्नित्यम् इति सूत्रेण तत्र लुक्लोपः भवति। तत्र एक मात्रच् इति प्रत्ययः, मात्रच् प्रत्ययः प्रमाणे द्वयसच् मात्रच् इति सूत्रं, तेन मात्रच् प्रत्ययः भवति। तस्य मात्रच् प्रत्ययस्य पश्यतु अत्र प्रमाणे द्वयसच् इति तत्र दत्तमस्ति। तत्र एवम् अस्ति, मात्रच् इति प्रत्ययः भवति। मात्रच् इति प्रत्ययस्य तत्र प्रमाणे लो द्विगोर्नित्यम् इति वार्तिकमस्ति। प्रमाणे लो द्विगोर्नित्यम् इति वार्तिकं। तेन वार्तिकेन अत्र मात्रच् इत्यस्य लुक् लोपः भवति, तद्धित लुक् लोपः भवति। विवरणम् एतदर्थं करोमि, तत्र द्विगुसमासः इति दर्शयितुम्, अनन्तरं तत्र तद्धित प्रत्ययस्य लुक् लोपः अस्ति इति दर्शयितुं च। तर्हि किमस्ति? प्रमाणे लो द्विगोर्नित्यम् इति वार्तिकेन तत्र लुक् लोपः भवति। तर्हि किं भवति रूपं? द्विकाण्ड इति भवति। किं भवति? द्विकाण्ड इति शब्दः निष्पद्यते। ततः वयम् अग्रे गच्छामः। द्विकाण्ड इति शब्दः भवति। पश्यतु, इति प्रातिपदिकं भवति। तत्र द्वे काण्डे प्रमाणम् अस्याः क्षेत्रभक्तेः इत्यर्थे द्विकाण्डशब्दात् अयं द्विगुसमासः। द्विगुसमासः इति कृत्वा तस्मात् ङीपु प्रत्ययः भवितुम् अर्हति। द्विगोः इति ङीपु प्रत्ययः भवितुम् अर्हति। ङीपु प्रत्ययस्य तत्र संभावना अस्ति। ङीपु प्रत्ययः भवितुम् अर्हति, तथापि तत्र किं भवति? तस्य तत्र निषेधः क्रियते अनेन सूत्रेण। तस्य निषेधः अनेन सूत्रेण क्रियते। तत्र निमित्तं पश्यामः। द्विगुसमासः, उत्तरपदं काण्डशब्दः, तस्मात् मात्रच् प्रत्ययः तद्धित प्रत्ययः आगतः, तस्य तद्धित प्रत्ययस्य लुक् लोपः जातः। अनन्तरं क्षेत्रभक्ति विषयः इत्युक्ते क्षेत्रवाच्यत्वम् अस्ति। तर्हि सर्वविध निमित्तानि सन्ति। द्विगुसमासः, काण्डान्तशब्दः, तद्धित लुक्, क्षेत्रवाच्यत्वम्
इति चत्वारि निमित्तानि अपि सन्ति इति कृत्वा तत्र किं भवति द्विगोः इति सूत्रेण यः ङीप् भवितुमर्हति तस्य अनेन सूत्रेण निषेधः क्रियते। निषेधे सति पुनः अजाद्यदष्टाप् इति सूत्रेण टाप् प्रत्ययः भवति। ङीप् निषेधः भवति, अजाद्यदष्टाप् इति टाप् प्रत्ययः भवति। टाप् प्रत्ययः भूत्वा तत्र किं भवति द्विकाण्डा इति तत्र प्रातिपदिकं भवति। तस्मात् सुप्रत्यये सुप्रत्ययस्य हल्ङ्यादिलोपे द्विकाण्डा इति तत्र शब्दः भवति इति रूपं भवति प्रथम एकवचने। द्विकाण्डा इति तत्र अस्ति। तदेव तत्र मात्रचः तत्सर्वं यत् प्रतिपादितं तत्सर्वं टेक्स्ट् मध्ये दत्तमस्ति, भवन्तः पठितुं शक्नुवन्ति। एतत् मया उक्तसूत्राणि पश्यतु। प्रमाणे द्वय सच् इति सूत्रेण इति विहितस्य किं मात्रचः प्रमाणे लः द्विगोर्नित्यम् इति तत्र लुक्लोपः इति एतत् सर्वम् अत्र दत्तमस्ति, भवन्तः द्रष्टुं शक्नुवन्ति। यदा तत्र द्विकाण्डशब्दस्य रूपसिद्धिविषये अत्र दत्तमस्ति। द्विकाण्डशब्दस्य कथं रूपसिद्धिः भवति इति। तत्र एकः प्रश्नः, क्षेत्रवाच्ये इति किमर्थं? क्षेत्रसम्बन्धी भवति, क्षेत्रविषयः अन्यत्र न भवति। प्रत्युदाहरणं द्विकाण्डी रज्जुः इति प्रत्युदाहरणम् अस्ति। तत्र द्विकाण्डी इति तत्र दत्तमस्ति। क्षेत्रविषये द्विकाण्डी द्वे काण्डे प्रमाणम् अस्याः इति रज्जुः। रज्जुः क्षेत्रविषयः नास्ति, अत्र क्षेत्रभक्तिः वा तादृशविषयः नास्ति रज्जुः। तेन कारणेन तत्र किं न भवति, तत्र अयं निषेधः न भवति, ङीप् निषेधः न भवति। कारणम् अत्र रज्जुविषयः न तु क्षेत्रविषयः, तस्मात् अत्र ङीप् निषेधः नास्ति। तादृशस्थानेषु ङीप् निषेधः न भवति। क्षेत्र इतरेषु वाच्येषु ङीप् निषेधस्य व्यावृत्तिनिमित्तं तत्र सूत्रे तत्र क्षेत्रे इति शब्दः प्रयुक्तः। क्षेत्रे इति शब्दस्य प्रयोजनं एतदस्ति, क्षेत्रवाच्य इतर अर्थेषु, क्षेत्रवाच्यं विहाय अन्येषु अर्थेषु किं न भवति, तत्र तत्र ङीप् निषेधः न भवति। ङीप् निषेधः न भवति। तत्र तु साक्षात् ङीप् प्रत्ययः भवति, द्विकाण्डी इति रूपं भवति। द्विकाण्डी इति रूपं भवति। तत्र एतावत् तस्य विवरणमस्ति। एतेन सह एतत् सूत्रमपि तत्र समाप्तं। किं सूत्रमस्ति? काण्डान्तात् क्षेत्रे इति सूत्रं। काण्डान्तात् क्षेत्रे इति सूत्रं। तर्हि एतत् समाप्य एवम् अपरः कश्चन शब्दः पुरुषात् प्रमाणे अन्यतरस्याम् इति तत्र अग्रिमं सूत्रं। पुरुषात् प्रमाणे अन्यतरस्याम् इति तत्र सूत्रमस्ति। पुरुषात् इति शब्दः, प्रमाणे इति शब्दः, अन्यतरस्याम् इति शब्दः इति शब्दत्रयम्। पुरुषात् इति पंचमी एकवचनं, प्रमाणे इति सप्तमी एकवचनं, अन्यतरस्याम् इति सप्तमी एकवचनम्। अत्रापि ङीप् निषेधः क्रियते, परन्तु वैकल्पिकमस्ति। अन्यतरस्याम् इति अस्ति, अन्यतरस्याम् इति अस्ति स्त्रीत्ववचने। अनुवृत्ति ङीप् इति अनुवर्तते। ङीप् इति अनुवर्तते, ऋण्येभ्यो ङीप्,
द्विगोः इति सूत्रम् अनुवर्तते। पूर्वसूत्रात् अपरिमाण इति सूत्रात् न इति तद्धितलुकि इति च अनुवर्तते। तत्र पुनः अनुपसर्जना स्त्रियाम् इति अधिकारद्वयम् अन्ये सर्वे यथा पूर्वं भवति। अत्रापि द्विगोः तद्धितलुकि इत्येव। अत्रापि समानं पूर्वतरं यदुक्तं सर्वे ते एव विषयाः। द्विगुसमासः तद्धितलुक्, द्विगुसमासः तद्धितलुक् भवति। तत्र एतद्वयं समानं भवति। तदा अत्र विशेषः अस्ति पुरुषाद्। पुरुषाद् तत्र प्रमाणे यः पुरुषशब्दः तदन्तात् प्रमाणार्थवाजी पुरुषशब्दः। पुरुषशब्दः यत्र प्रमाणार्थे प्रयुज्यते, प्रमाणे यः पुरुषः शब्दः तदन्तात् द्विगोः तद्धितलुकि अन्यतरस्यां न ङीप् प्रत्ययः भवति। विकल्पनिषेधः विकल्पेन क्रियते। कथं पुरुषः प्रमाणं भवति? एकस्य पुरुषस्य हाइट इति, तर्हि एकपुरुषपरिमाण, द्वयोः पुरुषयोः परिमाण तावद् इति परिमाणार्थे भवति। यदा अत्र उदाहरणेन भवतः अवगन्तुं शक्नुवन्ति। द्वौ पुरुषौ प्रमाणम् अस्याः इत्यर्थे द्विपुरुषा परिखा। परिखा इत्युक्ते परिखा इति शब्दस्य कः अर्थः? परिखा किं वदति, किं परिखा इत्युक्ते तदस्ति खलु, किं यदा यदा राज भवनादिकं भवति तस्य कॉम्पौण्ड् वाल् भवति, तदनन्तरं तत्र यः गर्तः भवति सः परिखा इति उच्यते। परिखा इति शब्दस्य सः अर्थः अस्ति। परिखा इति उच्यते तस्य। परिखा इति यदा तत्र एवमस्ति, किं वदामः, तत् यदा दुर्गादीनां रक्षणाय यद् निर्माणं करोति, दुर्गः भवति खलु, दुर्गादीनां रक्षणाय यः गर्तः भवति तस्य चतुर्षु भागेषु किं वदति, खाई इति वदति खलु, खाई इति वदति हिन्दीभाषायां। तत्र परिखा इति अस्ति सः शब्दः। तत्र गर्तः भवति, गर्तः इव भवति। तदनन्तरं तत्र यदा आवश्यकता एतादृशविषये बाहुबली इत्यादि चलनचित्राणि पश्यन्तु, तत्र द्रष्टुं शक्यते। तावत् पर्याप्तं विवरणं। परिखा इति उच्यते। तर्हि तत्र तस्य गर्तस्य किं भवति, सः गर्तः भवति, खायी भवति, तस्य परिमाणमस्ति द्वौ पुरुषौ इति। अर्थात् एकपुरुषस्य परिमाणमिति किं वदति, तत्र पञ्चहस्तः इति सामान्यतः। पञ्चहस्तः एकपुरुषस्य हाइट इति तत्र परिमाणः। तर्हि एवं द्वौ पुरुषौ इति तत्र अस्ति। द्वौ पुरुषौ प्रमाणम् इति अस्ति। तत्र द्वौ पुरुषौ प्रमाणम् अस्याः परिखायाः। द्वौ पुरुषौ प्रमाणम् अस्याः परिखायाः इत्यर्थे द्विपुरुषा परिखा इति अस्ति। द्विपुरुषा परिखा इत्यपि अस्ति, द्विपुरुषी परिखा इत्यपि भवति। उभयमपि भवति। विकल्पेन ङीप् निषेधः। अत्र प्रमाणे यः पुरुषः तदन्ताद् किं भवति, तदन्ताद् द्विगोः ङीप् वा स्यात् तद्धितलुकि इति अस्ति विषयः। तत्रापि तर्हि स्पष्टं, तत्र निमित्तं किं किम् अस्ति, पुरुषशब्दः भवति। तत्र द्विगुसमासः, पुरुषशब्दः प्रमाणार्थे भवति, तद्धितलुक् भवति। तादृश प्रातिपदिकात् द्विगोः इति सूत्रेण यः ङीप् प्रत्ययः भवति तस्य ङीप् प्रत्ययस्य विकल्पेन निषेधः क्रियते अनेन सूत्रेण। तर्हि विकल्प ङीप् निषेध विकल्पः अस्य सूत्रस्य आशयः।
ङीप् निषेध विकल्पः विकल्पत् विकल्पेन ङीप् निषेधः द्विगोः इति सूत्रेण नित्यं प्राप्त ङीप् प्रत्ययः सः प्रत्ययः विकल्प्यते अत्र सः प्रत्ययः विकल्प्यते तदेव भवति खलु स प्रत्ययः विकल्पेन भवति इति ङीप् निषेधः विकल्प्यते इत्युक्ते तत्र किमस्ति ङीप् प्रत्ययः वा स्यात् इत्यर्थः तर्हि पूर्वोक्तसूत्रस्य विकल्पः वा स्यात् विकल्पेन तत्र प्रमाणे यः पुरुषः तदन्तात् द्विगोः ङीप् वा स्यात् द्वौ पुरुषौ प्रमाणम् अस्याः सा द्विपुरुषी अथवा द्विपुरुषा वा परिखा इति अस्ति। द्विपुरुष शब्दः तत्र किमस्ति द्विपुरुष शब्दः तत्रापि एवमेवम् अस्ति द्वौ पुरुषौ प्रमाणम् अस्याः तद्धितार्थ उत्तरपद समाहारे च इति तत्र समासः द्विगुसमासः प्रमाणे द्वयसद् दग्नच् मात्रचः इति मात्रच् प्रमाणे लः द्विगुर्नित्यम् इति लुक् इति कथं भवति द्विपुरुष इति शब्दः भवति एवं प्रातिपदिकं भवति द्विपुरुष तावत्पर्यन्तं भवन्तः जानन्ति पूर्वोक्तप्रकारेणैव समासः तद्धितमात्रच् प्रत्ययः मात्रच् प्रत्ययस्य लुक् लोपः तर्हि द्विपुरुष इति भवति पुरुषवाचक शब्द पुरुष इति प्रमाणमस्ति अत्र तेन कारणेन तत्र किं भवति अनेन सूत्रेण विकल्पेन ङीप् तर्हि द्विपुरुष इ इति भवति ङीप् भवति चेत् इ तर्हि किं भवति द्विपुरुषी द्विपुरुषी इति भवति तत्र यस्य इति च इति अकारलोपः भवति अपरः शब्दः अस्ति तत्र तर्हि एवम् एतदेकं रूपं भवति तदनन्तरम् अपररूपं भवति द्विपुरुष शब्दात् ताप् तर्हि कथं भवति द्विपुरुषा इति भवति द्विपुरुषा इति प्रातिपदिकं भवति उभयत्रापि सुप्रत्यये तत्र द्विपुरुषी परिखा इत्यपि रूपमस्ति द्विपुरुषा परिखा इत्यपि रूपमस्ति इति रूपद्वयं तत्र अस्ति तदेव तत्र उदाहरणे दत्तं तत्र किमस्ति प्रमाणे यः पुरुषः तदन्तात् द्विगोः ङीप् वा स्यात् द्वौ पुरुषौ प्रमाणम् अस्याः इति सा द्विपुरुषी अथवा द्विपुरुषा परिखा परिखा इति शब्दस्य विवरणं मया कृतमस्ति अग्रिमं सूत्रम् किञ्चित् प्रकरणान्तरं गच्छते प्रकरणान्तरमस्ति तत्र पञ्चमाध्यायस्य चतुर्थपादस्य सूत्रमस्ति अनङ्-आदेशविधायकं सूत्रमस्ति अनङ् इति आदेशविधायकं सूत्रमस्ति तदनन्तरं पुनः तेनैव सह कनेक्टेड् अग्रिमं सूत्रम् आयाति बहुव्रीहेः ऊथसः ङीष् इति ङीष् प्रत्ययविधायकं भवति तर्हि तद् ङीष् प्रत्ययविधानार्थं तत्र एकम् अपरं सूत्रम् आनुषङ्गिकं सूत्रं तत्र दत्तमस्ति ऊथसः अनङ् इति अस्ति ऊथस् इति शब्दः ऊथस् इति यदा ऊथस् इति शब्दः अस्ति तत्र गोविशेषः गवां विशेषरूपेण अयं शब्दः तत्र प्रयुज्यते गावः विशेषणं गावः स्तनप्रदेशः तद्भागः ऊथः इत्युच्यते ऊथः इति यत्र दोहनं प्रचलति दोहनस्थानं तत्र ऊथः इति शब्दः तेन तत्र एवमस्ति ऊथ अन्तस्य बहुव्रीहेः अनङ् आदेशः स्यात् स्त्रियाम् इति स्त्रीत्वविवक्षायां तत्र अनङ् इति आदेशः भवति इति अस्ति बहुव्रीहेः ऊथान्तस्य शब्दस्य
ऊथस् इति शब्दः अन्ते भवति तादृशस्य शब्दस्य तत्र किं भवति तत्र अयं एतद् भवति तत्र किम् अनङ् इति आदेशः भवति इति अस्ति सूत्रं पश्यामः अत्रापि पश्यतु ऊथसो अनङ् ऊथसः अनङ् बहुव्रीहेः इति बहुव्रीहौ इति अनुवर्तते अत्र बहुव्रीहौ सत्यक्ष्णोः स्वाङ्गाषच् इति सूत्रात् बहुव्रीहौ इत्रि इति तत्र अनुवर्तते तर्हि ऊथसः बहुव्रीहेः अनङ् इति भवति तत्र बहुव्रीहौ सत्यक्ष्णोः इति अनुवर्तते तत्र तस्य किं भवति तत्र वस्तुतः बहुव्रीहौ इति सप्तमी अस्ति तर्हि तत्र किं करोति तत्र बहुव्रीहेः इति षष्ट्यन्तरूपेण तस्य परिवर्तनं क्रियते अत्र अस्माकं परिवर्तितं करोति तत्र उदाहरणम् अग्रिमसूत्रे ददाति परन्तु अस्माकम् अनङ् आदेशस्य इति निमित्तं तत्र किं करणीयं तद् एकवारं तत्र वयं पश्यामः किमस्ति कुण्डम् इव ऊथः यस्याः इत्यर्थे कुण्डोध्नी इति शब्दः अस्ति कुण्डम् इव ऊथः अस्याः इति कुण्डोध्नी इति शब्दः कुण्डोध्नी इति शब्दः अग्रिमसूत्रं भवति तस्मात् अनन्तरमेव पूर्णप्रक्रिया भवति तत्र वस्तुतः एव तदा वयं पश्यामः कुण्डोध्नी इति भवति शब्दः एषः अस्ति तर्हि ऊथः अत्र सूत्रार्थं पश्यतु ऊथोऽन्तस्य बहुव्रीहेः अनङ्गादेशः इति तत्र उक्तमस्ति तेन किं भवति अनेन सूत्रेण तत्र कुण्डोघ्न इति शब्दः निष्पन्नः भवति तत्र समासः कुण्डोघ्न इति भवति कुण्ड ऊथस् इति भवति कुण्ड ऊथस् इति भवति चेत् तत्र अनेकमन्यपदार्थे इति सूत्रेण तत्र समासः भवति कुण्ड ऊथस् इति अस्ति खलु बहुव्रीहिसमासः तर्हि विभक्तिलोपः भवति विभक्तिलोपः अपि भवति चेत् तत्र किं भवति कुण्ड इति शब्दः भवति के शब्दः कुण्ड इति शब्दः तदनन्तरम् ऊथस् भवति ऊथस् तत्र गुणः भवति चेत् कथं भवति कुण्डोथ एकक्षणं कुण्डोधस् एवं भवति कुण्डोध इति भवति गुणः भवति चेत् कुण्डोधस् इति कुण्डोधस् इति भवति कुण्डोधस् इति स्थिते तत्र किं भवति सकारस्य कुण्डोधस् इति सकारः भवति तस्य स्थाने किं भवति अनङ्गादेशः भवति अनेन सूत्रेण बहुव्रीहेः अनङ्गादेशः इति उक्तं तर्हि कस्य स्थाने भवति अन्तस्य सकारस्य स्थाने अनङ्गादेशः भवति तत्र तर्हि किं भवति ङ इत्यस्य तत्र किं भवति सकारात् कुण्डोधस् सकारस्य स्थाने न कुण्डोधस् इति तस्मात् अनङ् भवति तर्हि कुण्डोधस् इति तत्र किं भवति कुण्डोधन्
एवं भवति कुण्डो इति भवति धा भवति तत्र पुनः किं भवति सकारस्य अन्यति अनङ् सकारस्य अनङ् भवति खलु आम् निच्च इत्यनेन निच्च इत्यनेन अन्त्यस्य स्थाने नकारस्य इत्संज्ञा भवति तत्र परिरूप एकादेशः राइट कुण्डो अन अन कुण्डोधन अन अकारः उच्चारणार्थं नकारस्य लोपः राइट अकारस्य उच्चारणार्थत्वे तदनन्तरं पुनः किं भवति नकारस्य संज्ञालोपे कुण्डोध अन् इति भवति कुण्डोध अन् इति स्थिते तत्र किं भवति कुण्डोधन् पररूप एकादेश कुण्डोधन इति प्रातिपदिकं भवति कुण्डोधन इति प्रातिपदिकं भवति कुण्डोधन इति स्थिते इति एतावत्पर्यन्तम् इदानीम् अनङ् इति एतस्य सूत्रस्य विवरणम् अस्ति ऊधसो अनङ् इत्यस्य उदाहरणम् एतावत्पर्यन्तम् इदानीम् अनङ् आदेशे सति तत्र किं भवति कुण्डोधन इति भवति कुण्डोधन इति भवति कुण्डोधन एतावत्पर्यन्तं तत्र अनङ् आदेशे कृते तत्र इदानीं कुण्डोधन इति प्रातिपदिकं कुण्डोधन इति प्रातिपदिके तत्र किं भवितुमर्हति तत्र अन उपधालोपिनो अन्यतरस्याम् इति सूत्रेण वैकल्पिक ङीप् नकारान्त शब्दः अस्ति इति कृत्वा ऋन्नेभ्यो ङीप् वैकल्पिक ङीप् अपि भवितुमर्हति तत्र तत्र डापुभाभ्याम् इति सूत्रेण तत्र वैकल्पिक डाप् अपि भवितुमर्हति तदेव अनङि कृते डाप् ङीप् निषेधेषु प्राप्तेषु इति अस्ति डाबुभाभ्याम् इति वैकल्पिक डाप् अन उपधालोपिनः इति अन्यतरस्याम् इति वैकल्पिक ङीप् तथा एतयोः द्वयोः अभावपक्षे ऋन्नेभ्यो ङीप् इति एतत् सर्वं भवति परन्तु तत्र अनोबहुव्रीहेः इति सूत्रेण किं भवति तस्य निषेधः अपि अस्ति अनोबहुव्रीहेः तदेकं सूत्रं पश्यामः किमर्थम् इति तद् एकक्षणम् अनोबहुव्रीहेः इति अस्ति अन्नन्दाद् ङीप् अन्नन्दाद् बहुव्रीहेः स्त्रियां ङीप् प्रत्ययः न भवति इति निषेधः अस्ति पश्यतु एतत् सूत्रम् एकवारं नोट् कृत्वा स्थापयतु कारणं तत्र किं किं भवितुमर्हति तत्र अन उपधालोपिनो अन्यतरस्याम् इति सूत्रेण तत्र वैकल्पिक ङीप् भवितुमर्हति ऋन्नेभ्यो ङीप् इति सूत्रेण तत्र ङीप् प्रत्ययः भवितुमर्हति कारण नकारान्त शब्दः एषः परन्तु अयं नियमः अस्ति यस्य बहुव्रीहेः अन्नन्तत्वमस्ति अन्नन्तात् बहुव्रीहेः स्त्रियां ङीप् प्रत्ययः न भवति इति निषेधः अस्ति विषयः ज्ञातः खलु अर्थात् कुण्डोधन् इति अस्ति ऊधस् इति शब्दः तस्मात् अन्न प्रत्ययः तर्हि कुण्डोधन् इति नकारान्त शब्दः भवति कुण्डोधन् तस्मात् ऋन्नेभ्यो ङीप् इति ङीप् भवितुमर्हति अन उपधालोपिनो अन्यतरस्याम् इति वैकल्पिक ङीप् विकल्पस्य विकल्पेन ङीप् भवितुमर्हति तत्र एतत् सर्वं तत्र भवितुमर्हति तर्हि डाप् ङीप् निषेधे सति तत्र अग्रिमं सूत्रं तत्र किं भवति अग्रिमसूत्रं तत्र अस्ति बहुव्रीहेः ऊधसः ङीष् इति तत्र अपवादरूपेण अत्र ङीष् प्रत्ययः विधि बहुव्रीहेः ऊधोन्तात् बहुव्रीहेः ङीष् स्यात् स्त्रिया स्त्रीत्वविवक्षायाम् ऊधान्त ऊध शब्दः यस्य अन्ते भवति तादृश बहुव्रीहि समासात् तत्र किं भवति ङीष् प्रत्ययः भवति इति अस्ति ङीप् निषेधे प्राप्ते
तत्र किं भवति तदेव इति अनङ्गीकृते तत्र पश्यतु डाप् डाप् ङीप् निषेधेषु प्राप्तेषु तत्र किं भवति बहुव्रीहेः ऊधसः ङीष् इति अग्रिमं सूत्रं तेन सूत्रेण तत्र ङीष् प्रत्ययः विधीयते कुण्डो तस्मिन् विषये अहं पुनः एतस्य सूत्रस्य विवरणं पूर्णरूपेण वयं श्वः पश्यामः एतस्य पदच्छेदः वा अनुवृत्तिः वा तादृशं सर्वं वयं श्वः पश्यामः एतेन सूत्रेण सह वयम् अग्रिमवर्गस्य आरम्भं कुर्मः इदानीं कुण्डोधन् इति तत्र वयं तिष्ठामः एतस्य अवशिष्टभागः श्वस्तनवर्गे पश्यामः इदानीं शान्तिमन्त्रेण अलङ्कुर्मः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। धन्यवादः। धन्यवाद महोदय। पुनर्मिलामः। धन्यवाद। धन्यवाद महोदय।